ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ चतुर्थं दशकम्। अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनं च। कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढमनी सुखासनम् पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मना सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोतमहरालये यदा शेषवक्त्रदहनोष्मणार्द्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते सौविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशं सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति
चतुर्थं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये। मायायाङ्गुनसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम्। नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रे स्थितिः। तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना। कालः कर्मगुणाश्च जीवनिवहा विश्वं च कार्यौ विभो। चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः। तेषान्नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकाम्। बिभ्राणे त्वयि चुक्षुवे त्रिभुवनी भावाय माया स्वयम्। मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च। प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम्। माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान्। भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः। कालादिप्रतिबोधिताथ भवता संशोधिता च स्वयं। माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं। जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वन्महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोति बहुलौ विष्णो भवत्प्रेरणात्। सोऽहं च त्रिगुणक्रमात्रिविधतामासाद्य वैकारिकः। भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना। देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनः। वह्नीन्द्राच्युतमित्रकान् विधुविदिः श्रीरुद्रशारीरकान्। भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम्। तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत्। जातास्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः। तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात्। शब्दाद्व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतम्। तस्माद्रूपमतो महोऽथ चरसन्तोऽयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितम्। भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात्। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक्। नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशन्। चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः। अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः। निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाह्वयम्।
साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमान्त्रायस्व सर्वामयात्। इति श्रीमन्नारायणीये विराट्पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति। पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन्। जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे। क्षोणीतलं च घनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे। ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम्। एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते। त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवघनास्तव केशपाशाः। उल्लासि चिल्ल्ययुगलं द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे। निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे। लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च दशनाश्च दंश्रा। मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः। सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः। पृष्ठं त्वधर्म इह देवमनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष। कुक्षिः समुद्रनिवहावसनं तु सन्ध्ये शेपः प्रजापतिरसौ वृषणौ च मित्रः। श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनं तु कालः। विप्रादिवर्णभवनौ वदनाब्जबाहुचारूरुयुग्मचरणं करुणाम्बुधे ते। संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः। नाड्यः सरित्समुदयस्तरवश्च रोमजीयादिदौ वपुरनिर्वचनीयमीश। ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः। तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान्। इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च। एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं।
यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकारविकसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयम् बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पतेतपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत्पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामावदातत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदीप्राकृति श्रीवत्साङ्कितमातकौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशान्तवरूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।